श्रीवेदसारशिवस्तोत्रम् पशूनां पतिं पापनाशं परेशं गजेन्द्रस्य कृतिं वसानं वरेण्यम् जटाजूटमध्ये स्फुरद्गाङ्ग स्मरामि स्मरारिम् महेशं सुरेशं सुरारातिनाशं विभुं विश्वनाथं विभूत्यङ्गभूषम् विरूपाक्षमिन्द्वर्कवह्नित्रिनेत्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रम् ीशं गणेशं गले नीलवर्णं गवेन्द्राधिरूढं गुणातीतरूपम् भवं भास्वरं भस्मनाभूषिताङ्गं भवानी कलत्रं भजे पञ्चवक्त्रम् शिवाकान्तशम्भोषशाङ्कार्भमूले शानशूलिं जटाजूटधारिं त्वमेको जगद्व्यापको विश्वरूपप्रसीद प्रसीद प्रभो पूर्णरूप परात्मानमेकं जगद्बीजमाद्यम् इतीहं निराकारमोङ्कारवेद्यम् यतो जायते पाल्यते येन विश्वं तमीशं भजे यत्र विश्वं न भूमिर्न चापो न वह्निर्न वायुर्न चाकाशमास्तेन तन्द्रा न निद्रा न चोष्णं न शीतं न देशो न वेशो न यस्य स्ति मूर्तिस्त्रिमूर्तिं तमीडे अजं शाश्वतं शिवं केवलं भासकं भासकानां तुरीयं तमः तहीनं प्रपद्ये परं पावनं द्वैतहीनम् नमस्ते विभो विश्वमूर्ते नमस्ते नमस्ते चिदानन्दमूर्ते नमस्ते नमस्ते तपोयोगम्य नमस्ते नमस्ते श्रुतिज्ञानगम्य शूलपाणे विभो विश्वनाथ महादेव शम्भो महेश त्रिनेत्र शिवाकान्त स्मरारे शम्भो महेशकरुणामयशूलपाणे गौरीपते पशुपते पशुपाशनाशिन् काशीपते करुणया जगदे तदेकः त्वं हंसिपासि विदधासि महेश्वरोऽसि त्वत्तो जगद्भवति देव भव स्मरारे त्वय्येव तिष्ठति जगन्मृड त्वय्येव गच्छति लयं जगदेतदीशा लिङ्गात्मके हरचराचर विश्वरूपिम् हरचराचर विश्वरूपिम् इति श्रीशङ्करभगवत्पादाचार्यविरचितम् वेदसारशिवस्तोत्रम्